रुद्रास्तिग्मतेजसः ॐ शं रुद्राः शं वसवः शमादित्याः शमग्नयः शन्नो महर्षयो देवाः शं बृहस्पतिः स्वाहा। ॐ ब्रह्म प्रजापते धाता लोका वेदाः सप्त ऋषयोऽग्नयः तैर्वै कृतं स्वस्तेन इन्द्रो मे शर्म यच्छतु ब्रह्मा मे शर्म यच्छतु विश्वे मे देवाः शर्म यच्छन्तु सर्वे मे देवाः शर्म यच्छन्तु। लोके सप्तर्षयो विदुः सर्वाणि शर्मवन्तु मे शर्मे अस्तु भयं मे अस्तु। शपथंदर చెప్పండి ఓం పృథివీ శాంతిః అంతరిక్షం శాంతిః ద్యౌః శాంతిః आपा शांतिः ओषधया शांतिः वनस्पतया शांतिः विश्वे में देवाः शांतिः सर्वे में देवाः शांतिः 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 साभिः शांतिभिः सर्वशांतिभिः शमयामोहम् यदिह घोरम् यदिह क्रूरम् यदिह पापम् तच्छान्तम् तच्छिवम् सर्वमेवा क्षमस्तु नः स्वाहा। ఇప్పుడు ఆయుష్ కోసం కొన్ని మంత్రాలతో ఆవుతిస్తాం. ఓం పశ్యేమా శరదా శతం స్వాహా ఓం జీవేమా శరదా శతం స్వాహా ఓం బుద్ధేమా శరదా శతం స్వాహా